स्वसंप्रदायग्रन्थानां यथा शक्ति यथा रुचि संस्कृते प्राकृते वापि कुर्यात् पठन पाठने स्वामी वार्ताः पठेन् नित्यं तथैव वचनामृतम् गुणातीत गुरुणां च चरितं भावतः पठेत् उपदेशाश्चरित्राणि स्वामी नारायण प्रभोः गुणातीत गुरुणां च सत्संगिनां हि जीवनम् अतस्तच्छ्रवणं कुर्याद् मननं निदिध्यासनं महिम्ना श्रद्धया भक्त्या प्रत्यहं शान्तचेतसा साम्प्रदायिकसिद्धान्तबाधकरं हि यद्वचः पठ्यं श्रव्यं न मन्तव्यं संशयोत्पादकं च यत् स्वामिनारायणे भक्तिं परां दृढयितुं हृदि गुरुहरेः समादेशाच्चातुर्मास्ये व्रतं चरेत् चान्द्रायणोपवासादिर्मन्त्रजपः प्रदक्षिणाः कथाश्रुतिर्दण्डवच्च प्रणामा अधिकास्तदा इत्येवमादिरूपेण श्रद्धया प्रीतिपूर्वकं हरिप्रसन्नतां प्राप्तुं विशेषां भक्तिमाचरेत् संप्रदायस्य शास्त्राणां पठनं पाठनं तदा यथा रुचि यथा शक्ति कुर्याद् नियमपूर्वकम्।